श्रीलक्ष्मी श्रीमहालक्ष्मी क्षीरसागरकन्यका उत्तिष्ठ हरिसम्प्रीते भक्तानां भाग्यदायिनी। श्रीलक्ष्मी श्रीमहालक्ष्मी क्षीरसागरकन्यका उत्तिष्ठ हरिसम्प्रीते भक्तानां भाग्यदायिनी। उत्तिष्ठोत्तिष्ठ श्रीलक्ष्मी विष्णुवक्षस्थलालये उत्तिष्ठ करुणापूर्णे लोकानां शुभदायिनी। उत्तिष्ठोत्तिष्ठ श्रीलक्ष्मी विष्णुवक्षस्थलालये उत्तिष्ठ करुणापूर्णे लोकानां शुभदायिनी। श्रीपद्ममध्यवसिते वरपद्मनेत्रे श्रीपद्महस्तचिरपूजितपद्मपादे श्रीपद्मजातजननी शुभपद्मवक्त्रे श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। श्रीपद्ममध्यवसिते वरपद्मनेत्रे श्रीपद्महस्तचिरपूजितपद्मपादे श्रीपद्मजातजननी शुभपद्मवक्त्रे श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। जाम्बूनदाभसमकान्ति विराजमाने तेजोस्वरूपिणि सुवर्णविभूषणाङ्गी सौवर्णवस्त्रपरिवेष्टित दिव्यदेहे श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। सर्वार्थसिद्धिप्रद विष्णुमनोनुकूले सम्प्रार्थिताखिल जनावन दिव्यशीले दारिद्र्यदुःखभयनाशिनि भक्तपाले श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। सर्वार्थसिद्धिप्रद विष्णुमनोनुकूले सम्प्रार्थिताखिल जनावन दिव्यशीले दारिद्र्यदुःखभयनाशिनि भक्तपाले श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। चन्द्रानुजे कमलकोमलगर्भजाते चन्द्रार्कवह्निनयने शुभचन्द्रवक्त्रे हे चन्द्रिका समसुशीतलमन्दहासे श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। श्रीयादिलक्ष्मि सकलेप्सितदानदक्षे श्रीभाग्यलक्ष्मि शरणागतदीनपक्षे ऐश्वर्यलक्ष्मि चरणार्चित भक्तरक्षे श्रीलक्ष्मी भक्तवरदे तव सुप्रभातम्। श्रीयादिलक्ष्मि सकलेप्सितदानदक्षे।